अथ पञ्चमोऽध्यायः। नारद उवाच नारद उवाच नारद उवाच देवदेव नमस्तेस्तु देवदेव नमस्तेस्तु देवदेव नमस्तेस्तु भूतभावनपूर्वज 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 तद्विजानीहि यज्ञानम् तद्विजानीहि यज्ञानम् तद्विजानीहि यज्ञानम् आत्मतत्त्वनिदर्शनम् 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 यद्रूपम् यदधिष्ठानम् यद्रूपम् यदधिष्ठानम् यद्रूपम् यदधिष्ठानम् यतसृष्टमिदम् प्रभो यतसृष्टमिदम् प्रभो यतसृष्टमिदम् प्रभो यत्संस्थम् यत्पदम् यच्च यत्संस्थम् यत्पदम् यच्च यत्संस्थम् यत्पदम् यच्च तत्तत्त्वम् वद तत्त्वतः तत्तत्त्वम् वद तत्त्वतः तत्तत्त्वम् वद तत्त्वतः सर्वम् ह्येतद्भवान् वेद सर्वम् ह्येतद्भवान् वेद सर्वम् ह्येतद्भवान् वेद भूतभव्यभवत्प्रभुः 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 करामलकवद्विश्वम् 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 विज्ञानावसितम् तव विज्ञानावसितम् तव विज्ञानावसितम् तव यद्विज्ञानो यदाधारो यद्विज्ञानो यदाधारो यद्विज्ञानो यदाधारो यत्परस्त्वम् यदात्मकः यत्परस्त्वम् यदात्मकः यत्परस्त्वम् यदात्मकः एकः सृजसि भूतानि एकः सृजसि भूतानि एकः सृजसि भूतानि भूतैरेवात्ममायया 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 आत्मन् भावयसेतानि आत्मन् भावयसेतानि आत्मन् भावयसेतानि न पराभावयन् स्वयम् न पराभावयन् स्वयम् न पराभावयन् स्वयम् आत्मशक्तिम् अवष्टभ्य आत्मशक्तिम् अवष्टभ्य आत्मशक्तिम् अवष्टभ्य ऊर्णनाभिरिवाक्लमः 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 नाहम् वेद परम् ह्यस्मिन् नाहम् वेद परम् ह्यस्मिन् नाहम् वेद परम् ह्यस्मिन् नापरम् न समम् विभो नापरम् न समम् विभो नापरम् न समम् विभो नामरूपगुणैर्भाव्यम् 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 सदसत्किञ्चिदन्यतः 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 स भवान्नचरद्घोरम् स भवान्नचरद्घोरम् स भवान्नचरद्घोरम् यत्तपस्सु समाहितः यत्तपस्सु समाहितः यत्तपस्सु समाहितः तेन खेदयसेनस्त्वम् तेन खेदयसेनस्त्वम् तेन खेदयसेनस्त्वम् पराशङ्काम् प्रयच्छसि पराशङ्काम् प्रयच्छसि पराशङ्काम् प्रयच्छसि एतन्मे पृच्छतः सर्वम् एतन्मे पृच्छतः सर्वम् एतन्मे पृच्छतः सर्वम् सर्वज्ञा सकलेश्वराम् सर्वज्ञा सकलेश्वराम् सर्वज्ञा सकलेश्वराम् विजानीहि यथैवेदम् विजानीहि यथैवेदम् विजानीहि यथैवेदम् अहम् बुद्ध्येनुशासितः अहम् बुद्ध्येनुशासितः अहम् बुद्ध्येनुशासितः ब्रह्मोवाच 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 सम्यक् कारुणिकस्येदम् सम्यक् कारुणिकस्येदम् सम्यक् कारुणिकस्येदम् वत्सते विचिकित्सितम् वत्सते विचिकित्सितम् वत्सते विचिकित्सितम् यदहम् चोदितः सौम्य यदहम् चोदितः सौम्य यदहम् चोदितः सौम्य भगवद्वीर्यदर्शने भगवद्वीर्यदर्शने भगवद्वीर्यदर्शने
नानृतं तव तच्चापि नानृतं तव तच्चापि नानृतं तव तच्चापि यता मां प्रब्रवीषि भोः यता मां प्रब्रवीषि भोः यता मां प्रब्रवीषि भोः अविज्ञाय परं मत्त अविज्ञाय परं मत्त अविज्ञाय परं मत्त एतावत्त्वं यतो हि मे एतावत्त्वं यतो हि मे एतावत्त्वं यतो हि मे येन स्वरोचिषा विश्वं येन स्वरोचिषा विश्वं येन स्वरोचिषा विश्वं रोचितं रोचयाम्यहं रोचितं रोचयाम्यहं रोचितं रोचयाम्यहं यटार्कोऽग्निः यथा सोमो यटार्कोऽग्निः यथा सोमो यटार्कोऽग्निः यथा सोमो यतर्क्षग्रहतारकाः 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 तस्मै नमो भगवते तस्मै नमो भगवते तस्मै नमो भगवते वासुदेवाय धीमहि वासुदेवाय धीमहि वासुदेवाय धीमहि यन्मायया दुर्जयया यन्मायया दुर्जयया यन्मायया दुर्जयया मां ब्रुवन्ति जगद्गुरुं मां ब्रुवन्ति जगद्गुरुं मां ब्रुवन्ति जगद्गुरुं विलज्जमानया यस्य विलज्जमानया यस्य विलज्जमानया यस्य स्थातुं ईक्षापथे मुया स्थातुं ईक्षापथे मुया स्थातुं ईक्षापथे मुया विमोहिता विकत्तन्ते विमोहिता विकत्तन्ते विमोहिता विकत्तन्ते ममाहमिति दुर्धियः ममाहमिति दुर्धियः ममाहमिति दुर्धियः द्रव्यं कर्म च कालश्च द्रव्यं कर्म च कालश्च द्रव्यं कर्म च कालश्च स्वभावो जीव एव च स्वभावो जीव एव च स्वभावो जीव एव च वासुदेवात् परो ब्रह्मन् वासुदेवात् परो ब्रह्मन् वासुदेवात् परो ब्रह्मन् न चान्योऽर्थोऽस्ति तत्त्वतः न चान्योऽर्थोऽस्ति तत्त्वतः न चान्योऽर्थोऽस्ति तत्त्वतः नारायण परा वेद नारायण परा वेद नारायण परा वेद देवानारायणाङ्गजाः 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 नारायण परालोका नारायण परालोका नारायण परालोका नारायण परामखाः नारायण परामखाः नारायण परामखाः नारायण परो योगो नारायण परो योगो नारायण परो योगो नारायण परं तपः नारायण परं तपः नारायण परं तपः नारायण परं ज्ञानं नारायण परं ज्ञानं नारायण परं ज्ञानं नारायण परागतिः नारायण परागतिः नारायण परागतिः तस्यापि द्रष्टुरीशस्य तस्यापि द्रष्टुरीशस्य तस्यापि द्रष्टुरीशस्य कूटस्थस्याखिलात्मनः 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 सृज्यं सृजामि सृष्टोऽहम् सृज्यं सृजामि सृष्टोऽहम् सृज्यं सृजामि सृष्टोऽहम् ईक्षयैवाभिचोदितः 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 सत्त्वं रजस्तम इति सत्त्वं रजस्तम इति सत्त्वं रजस्तम इति निर्गुणस्य गुणास्त्रयः निर्गुणस्य गुणास्त्रयः निर्गुणस्य गुणास्त्रयः स्थितिसर्गनिरोधेषु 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 गृहीता मायया विभोः गृहीता मायया विभोः गृहीता मायया विभोः कार्यकारणकर्तृत्वे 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 द्रव्यज्ञानक्रियाश्रयाः द्रव्यज्ञानक्रियाश्रयाः
द्रव्यज्ञानक्रियाश्रयाः बध्नन्ति नित्यदा मुक्तम् बध्नन्ति नित्यदा मुक्तम् बध्नन्ति नित्यदा मुक्तम् मायिनम् पुरुषम् गुणाः मायिनम् पुरुषम् गुणाः मायिनम् पुरुषम् गुणाः स एष भगवान् लिङ्गैः स एष भगवान् लिङ्गैः स एष भगवान् लिङ्गैः त्रिभिरेभिरदोक्षजः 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 स्वलक्षितगतिर्ब्रह्मन् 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 सर्वेषाम् ममजेश्वरः सर्वेषाम् ममजेश्वरः सर्वेषाम् ममजेश्वरः कालम् कर्म स्वभावम् च कालम् कर्म स्वभावम् च कालम् कर्म स्वभावम् च मायेषु मायया स्वया मायेषु मायया स्वया मायेषु मायया स्वया आत्मन् यदृच्छया प्राप्तम् आत्मन् यदृच्छया प्राप्तम् आत्मन् यदृच्छया प्राप्तम् विबुभूषुरुपाददे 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 कालाद्गुणव्यतिकरः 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 परिणामस्वभावतः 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 कर्मणो जन्म महतः कर्मणो जन्म महतः कर्मणो जन्म महतः पुरुषाधिष्ठितादभूत् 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 महतस्तु विकुर्वाणात् महतस्तु विकुर्वाणात् महतस्तु विकुर्वाणात् रजःसत्त्वोपबृंहितात् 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 तमः प्रधानस्त्वभवत् तमः प्रधानस्त्वभवत् तमः प्रधानस्त्वभवत् द्रव्यज्ञानक्रियात्मकः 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 सोऽहङ्कार इति प्रोक्तो सोऽहङ्कार इति प्रोक्तो सोऽहङ्कार इति प्रोक्तो विकुर्वन् समभूत्त्रिधा विकुर्वन् समभूत्त्रिधा विकुर्वन् समभूत्त्रिधा वैकारिकस्तैजसश्च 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 तामसश्चेति यद्विधा तामसश्चेति यद्विधा तामसश्चेति यद्विधा द्रव्यशक्तिः क्रियाशक्तिः द्रव्यशक्तिः क्रियाशक्तिः द्रव्यशक्तिः क्रियाशक्तिः ज्ञानशक्तिरिति प्रभो ज्ञानशक्तिरिति प्रभो ज्ञानशक्तिरिति प्रभो तामसादपि भूतादेः तामसादपि भूतादेः तामसादपि भूतादेः विकुर्वाणादभून्नभः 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 तस्य मात्रा गुणः शब्दो तस्य मात्रा गुणः शब्दो तस्य मात्रा गुणः शब्दो लिङ्गम् यद्द्रष्टृदृश्ययोः लिङ्गम् यद्द्रष्टृदृश्ययोः लिङ्गम् यद्द्रष्टृदृश्ययोः नभसोत विकुर्वाणाद् नभसोत विकुर्वाणाद् नभसोत विकुर्वाणाद् अभूत्स्पर्शगुणोऽनिलः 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 परान्वयात् शब्दवंश्च परान्वयात् शब्दवंश्च परान्वयात् शब्दवंश्च प्राणवोजस्सहो बलम् प्राणवोजस्सहो बलम् प्राणवोजस्सहो बलम् वायोरपि विकुर्वाणात् वायोरपि विकुर्वाणात् वायोरपि विकुर्वाणात् कालकर्मस्वभावतः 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 उदपद्यत तेजो वै उदपद्यत तेजो वै उदपद्यत तेजो वै रूपवत् स्पर्शशब्दवत् रूपवत् स्पर्शशब्दवत् रूपवत् स्पर्शशब्दवत् तेजसस्तु विकुर्वाणात् तेजसस्तु विकुर्वाणात्
तेजसस्तु विकुर्वाणात् आसीदम्भोरसात्मकम् आसीदम्भोरसात्मकम् रूपवत्स्पर्शवच्चाम्भो घोषवच्च परान्वयात् विशेषस्तु विकुर्वाणात् अम्भसो गन्धवानभूत् परान्वयात् रसस्पर्श शब्दरूपगुणान्वितः वैकारिकान्मनोजज्ञे देवा वैकारिकादश दिग्मातार्कप्रचेतोष्वी वन्नीन्द्रोपेन्द्रमित्रकाः तैजसात्तु विकुर्वाणाद् इन्द्रियाणि दशाभवन् ज्ञानशक्तिः क्रियाशक्तिः बुद्धिः प्राणश्च तैजसौ श्रोत्रं त्वग्घ्राणदृग्जिह्वा वाग्दोर्मेढ्राङ्घ्रिपायवः यदैते सङ्गता भावा भूतेन्द्रियमनोगुणाः यदायतननिर्माणे न शेकुर्ब्रह्मवित्तमम् तदा संहत्य चान्योन्यम् भगवच्छक्तिचोदिताः सदसत्त्वमुपादाय चोभयम् सस्रजुर्ह्यदहाम् वर्षपूगसहस्रान्ते तदण्डम् उदगेशयम् कालकर्मस्वभावस्तो जीवो जीवम् अजीवयत् स एव पुरुषस्तस्मात् अण्ढम् निर्भिद्य निर्गतः सहस्रोर्वङ्घ्रिभाः वक्षः सहस्राननशीर्षवान् यस्येहावयवैर्लोकान् कल्पयन्ति मनीषिणः कट्यादिविरधः सप्त सप्तोर्ध्वम् जघनादिभिः
सप्तोर्ध्वम् जगनादिभिः पुरुषस्य मुखम् ब्रह्म पुरुषस्य मुखम् ब्रह्म पुरुषस्य मुखम् ब्रह्म क्षत्रमेतस्य बाहवः क्षत्रमेतस्य बाहवः क्षत्रमेतस्य बाहवः ऊर्वोर्वैश्यो भगवतः ऊर्वोर्वैश्यो भगवतः ऊर्वोर्वैश्यो भगवतः पद्भ्याम् शूद्रोऽभ्यजायत पद्भ्याम् शूद्रोऽभ्यजायत पद्भ्याम् शूद्रोऽभ्यजायत भूर्लोकः कल्पितः पद्भ्याम् भूर्लोकः कल्पितः पद्भ्याम् भूर्लोकः कल्पितः पद्भ्याम् भुवर्लोकोऽस्य नाभितः भुवर्लोकोऽस्य नाभितः भुवर्लोकोऽस्य नाभितः हृदा स्वर्लोक उरसा हृदा स्वर्लोक उरसा हृदा स्वर्लोक उरसा महर्लोको महात्मनः महर्लोको महात्मनः महर्लोको महात्मनः ग्रीवायाम् जनलोकश्च ग्रीवायाम् जनलोकश्च ग्रीवायाम् जनलोकश्च तपोलोकस्तनद्वयात् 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 मूर्धभिः सत्यलोकस्तु मूर्धभिः सत्यलोकस्तु मूर्धभिः सत्यलोकस्तु ब्रह्मलोकः सनातनः ब्रह्मलोकः सनातनः ब्रह्मलोकः सनातनः तत्कट्याम् चातलम् क्लृप्तम् तत्कट्याम् चातलम् क्लृप्तम् तत्कट्याम् चातलम् क्लृप्तम् ऊरुभ्याम् वितलम् विभोः ऊरुभ्याम् वितलम् विभोः ऊरुभ्याम् वितलम् विभोः जानुभ्याम् सुतलम् शुद्धम् जानुभ्याम् सुतलम् शुद्धम् जानुभ्याम् सुतलम् शुद्धम् जङ्गाभ्याम् तु तलातलम् जङ्गाभ्याम् तु तलातलम् जङ्गाभ्याम् तु तलातलम् महातलम् तु गुल्पाभ्याम् महातलम् तु गुल्पाभ्याम् महातलम् तु गुल्पाभ्याम् प्रपदाभ्याम् रसातलम् प्रपदाभ्याम् रसातलम् प्रपदाभ्याम् रसातलम् पातालम् पादतलत पातालम् पादतलत पातालम् पादतलत इति लोकमयः पुमान् इति लोकमयः पुमान् इति लोकमयः पुमान् भूर्लोकः कल्पितः पद्भ्याम् भूर्लोकः कल्पितः पद्भ्याम् भूर्लोकः कल्पितः पद्भ्याम् भुवर्लोकोऽस्य नाभितः भुवर्लोकोऽस्य नाभितः भुवर्लोकोऽस्य नाभितः स्वर्लोकः कल्पितो मूर्ध्ना स्वर्लोकः कल्पितो मूर्ध्ना स्वर्लोकः कल्पितो मूर्ध्ना इति वा लोककल्पना इति वा लोककल्पना इति वा लोककल्पना इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे पञ्चमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणम् गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।